नमो नमः। अधुना अहम् किञ्चित् भागवतस्य अमृतमयचरित्र ध्रुवचरितम् इति विषये वक्तुम् इच्छामि। ध्रुवः विमात्रा स्वकीय पित्रा च अपमानितो भूत्वा यदा समागच्छति तदा का स्थितिः भवति इति आलोचनायाः विषयः भवति। कथितमस्ति, आकर्ण्यशोपि भवदर्चन निश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः संदृष्ट नारद निवेदित मंत्रमर्ग त्वामाराध तपसा मधुकाननान्ते त्वामाराध तपसा मधुकाननान्ते। मधुकानने ध्रुवेण श्री परमात्मनः ध्यानं कृतं। तदा कः तस्य गुरुः आसीत्, केन मंत्रोपदेशः प्रदिष्टः, सः अन्य कः एव नासीत्, श्रीमन्नारदः एव आसीत्। सन्दृश्य नारद निवेदित मंत्रमार्ग, सन्दृष्ट नारद सन्दृष्ट दर्शापितम्, मार्गः दर्शापितः, केन दर्शापितः, नारदेन दर्शापितः। पुनः किंगेव कथितः श्री नारदेन, मन्त्रमार्गः तेन मन्त्रमार्गः अपि कथितः। कथं मन्त्रः उच्चारणीयः, कदा कदा कः कः मन्त्रः पठनीयः, कथमेव करणीयः पूजा पूजोपासना पूजोपासना कथं कथं करणीयः, सर्वविधिः एव तेन कथितः। आकर्ण्यसोऽपि भवदर्चन निश्चितात्मा, अर्थात् भगवन्तं प्राप्तुं या अर्चनविधयः आवश्यकताः वर्तन्ते सर्वं ज्ञात्वा एव, सर्वां विधिं ज्ञात्वा एव नगरात् पञ्चवर्षीयः बालः ध्रुमः निरगात्। पञ्चवर्षीयः ध्रुवः आसीत्, स्वल्पवर्षीयः, पञ्चवर्षीयः अधिकं नास्ति, पञ्चवर्षीयः बालकः मानी एव आसीत्, मानशीलः, मानः महतां धनं, महतां धनं एव मानः, ईदृशः मानः, मानववादि मानसम्पन्नः ध्रुवः पञ्चवर्षीयः अपि भयादिकं न कृत्वा, शोक्यं वर्षं न गणयित्वा नारदेन उपदिष्टः मधुकानने गत्वा वृक्षस्य अधः, मधुवृक्षस्य अधः एव ध्यानं कृतं। बहु सुन्दरतया कथितं। पुनश्च ते विषण हृदये नगरिङ्गतेन श्रीनारदेन परिशान्वितचित्तवृत्तौ बालास्तदर्पितमना क्रमवर्धितेन, बालस्तदर्पितमना क्रमवर्धितेन निन्ने कठोर तपसा
किल पञ्चमासान् निन्ने कठोर तपसा किल पञ्चमासान् ताते विषण्ण हृदये नगरिङ्गतेन सिनारदेन परिसन्वितचित्तवृत्तौ यदा पित्रा अपमानितो अभवत् ध्यानं कर्तुं जंगलं प्रति गतवान् मार्गे श्रीनारदेन उपदेशः उपदिष्टः चित्तवृत्ति धन्या अभवत् मनसि दृढनिश्चय भावना एव जागृता अभवत् बालस्ततर्पितमनः क्रमवर्धितेन श्रीविष्णुं प्रति तस्य मनसि स्पर्धितभावना एव जागृता अभवत् क्रमवर्धितेन अर्थात् अद्य यादृशः अस्ति श्वः अधिकः भविष्यति परश्वः ततोधिकं भविष्यति एवं क्रमवर्धितेन भावनया शयितो भूत्वा ध्रुवः पञ्चमासान् यावत् कठोरतपः अकरोत् ध्रुवः पञ्चमासान् यावत् कठोरतपः एव आचरितवान् अतीवप्रसन्नः अभवत् तत्र पञ्चमासान् यावत् कठोरतपः ध्रुवः तत्र करोति स्म पुनश्च किं भवति तपोबलनिरु छुषिते दिगन्ते देवार्थितास्त्वमुदयत् करुणार्द्रचेतः तद्रूपचिद्रस निलीनमते पुरस्तात् आविर्बभूविथ विभो गरुडाधिरूढम् आविर्बभूविथ विभो गरुडाधिरूढः आविर्बभूविथ विभो करुणाधिरूढम् तावत् तपोवननिरुच्छसिते दिगन्ते तावत् तपोवननिरुच्छसिते दिगन्ते यत्र सः तपः करोति स्म तपोवनमपि निरुच्छसितम् अभवत् जनः निःश्वासं नेतुं प्रश्वासं नेतुम् अपि असमर्थः अभवन् देवार्थितस्त्वम् उदयत् करुणार्द्रचेताः देवैः अर्थितः भगवान् विष्णुः अभवत् देवार्थितस्त्वम् उदयत् करुणार्द्रचेताः देवैः प्रार्थितः भगवान् करुणाभिः दयार्द्रः अभवत् दयालुचेतः अभवत् तद्रूपचित् रसनिलीनमतेः पुरस्तात् अर्थात् यः ध्रुवः भवतः रूपस्य चिन्तनेन अतीव व्याकुलः आसीत् यः श्रीविष्णोः रूपं चिन्तयित्वा प्रमत्तः एव अभवत् एतादृशस्य ध्रुवस्य समीपे गरुडाधिरूढः अनन्तशयनाधिरूढः सृष्टिपालनसंहार इत्यादीनां कारणस्वरूपः श्रीविष्णुः आविर्भावं कृतवान् आविर्भूतः अभवत् श्रीविष्णुः आविर्भूतः अभवत् तस्य समीपे अन्यः मार्गः नासीत् सर्वं परित्यज्य एव श्रीविष्णोः श्रीविष्णोः
श्री विष्णुं प्रति ध्यानं कृत्वा सः सर्वं परित्यज्य सर्वं परित्यज्य श्री विष्णोः ध्यानं कृत्वा वारं वारं श्री विष्णोः ध्यानं कृत्वा श्री विष्णोः स्मरणं कृत्वा तद्भिन्नम् अन्यं किमपि मनसि न समानीय सः अग्रे अग्रे आगच्छत्। अर्थात श्री विष्णोः ध्यानं कृत्वा तमेव प्राप्तुं मनसि निश्चय भावनां संस्थाप्य ध्रुवः निर्विकार भावेन अग्रे अगच्छत् इति कथनस्य आशयः। यथा कथितः तावत् तपोबलनिरुच्छसिते दिगन्ते देवार्थितस्तु मुदयत् करुणार्द्रचेताः तद्रूपचित्रस निलीनमतेः पुरस्तात् आविर्बभूविथ विभो गरुडाधिरूढः। गरुडस्य उपरि अधिरूढो भूत्वा श्रीविष्णुः ध्रुवस्य समीपे आविर्भूतः अभवत्। ध्रुवः तदा श्रीविष्णोः भावनया समृद्धः एव आसीत्। देवार्थितस्त्वम् उदयात् करुणाद्रचेताः सर्वे देवैः अपि श्रीविष्णोः अनुरुद्धः एव आसीत्। एतादृशैः देवैः अनिरुद्धः श्रीविष्णुः मधुकाननं प्रति आगतवान् ध्रुवं दर्शनं प्रदातुम्। अनेन एव ज्ञायते यत् श्रीविष्णोः मनसि भक्तं प्रति कीदृशी सहृदयभावना एव आसीत्। भक्तं प्रति प्रभुः परमकारुणिकः भवति, अत्र तादृशः भावः एव प्रकटितः। सर्वं विस्मृत्य सृष्टिं विस्मृत्य अन्यं कार्यं विस्मृत्य स्वयं विष्णुः एव ध्रुवस्य समीपे समागच्छत्। अत्र प्रभोः भक्तस्य चिन्ता कीदृशी भवति तादृशं वाक्यमेव कथितमस्ति। अस्माभिः ध्रुवस्य इव मनसि भक्तिभावं सम्पुष्य धारयित्वा श्रीविष्णुं प्राप्तुं मनसि धारणां बद्धां कृत्वा अग्रे गन्तव्यम् इति अयं पाठः अयं क्रमः अस्मान् शिक्षापयति। नमो नमः, नमो नमः।